ಶಿಖರಿಣಿ ಕ್ವನುನಾಮ ಕಿಯಚ್ಚಿರಂ ಕಿಮವಿಧಾನಮಸಾವಕರೋತ್ತಪ ಸುಮುಖಿಯೇನ ತವಾಧರ ಪಾಟಲಂ ದಶತಿ ಬಿಂಬಫಲಂ ಶುಕಶಾವಕ. एतावत्पर्यन्तम् एषः कविप्रौढोक्तिसिद्धं ध्वनिं प्रतिपादित. कविप्रौढोक्तिसिद्धेन स्वसम्भविना वस्तुना वस्तुध्वनिः इत्येवं रूपेण प्रदर्शितः. इदानीं तन्निबद्धस्य वेदिषति तन्निबद्धः कविनिबद्धः कविना पात्ररूपेण कल्पितः वक्ता तस्य प्रौढोक्तिद्वारा लभ्यमानः ध्वनिः इति प्रतिपादे. शिखरिणि क्वनुनाम कियच्चिरं किमभिधानमसावकरोत्तपः सुमुखी येन तवाधर पाटलं दशति बिम्बफलं शुकशावकः. कश्चित् प्रियतमायाः पुरस्तात् एवं वदति. प्रायः कुत्रचित् उद्याने प्रियतमम् आस्तां तत्र किमुच्यते लता बिम्बफलम् इति भवद्भिः ज्ञायते खलु. बिम्बफलम् इति एवं भवति. यदा पक्वं भवति तदा तत् रेड् भवति. तस्य वृक्षः न भवति, लता भवति. एतावदेव भवति, बहु बृहत् न भवति. बिम्बफलम् इति उच्यते. अत्रापि अस्ति, मार्केट् मध्ये लभ्यते. बहु लम्बितं न भवति, एतावदेव भवति बिम्बफलम्. यदा किञ्चित् पक्वं भवति रेड् भवति, अन्यथा ग्रीन् एव भवति. ग्रीन् मध्ये किञ्चित् वैट् कलर् शेड् अपि भवति, किञ्चित् वैट् शेड् भवति. लतायां भवति. तस्य पत्रमेवं भवति. बीजं लघुबीजं कृशं भवति. बीजम् एवं थिक् रौण्ड् न भवति. एषः कथयति, प्रियतमः वदति, शुकशावकः अयं शुकपोतः शुकशिशुः शुकपोतः शावकः क्वनु नाम शिखरी कुत्र वा पर्वते. शिखरी नाम पर्वतः. कस्मिन् वा पर्वते कियच्चिरं कियत् दीर्घकालपर्यन्तं किमभिधानं तपः अकरोत्. किन्नामकं तपः कृतवान्. न ज्ञायते इत्यर्थः. न ज्ञायते. कस्मिन् पर्वते कियत् दीर्घकालपर्यन्तं किं नामकं तपः कृतवान्. प्रश्नः, आश्चर्यम्. येन तपसा इत्यर्थः. सुमुखी हे सुंदरी, तवाधर पाटल तव नीच ओष्ठवत् पाटलं रक्तवर्णात्मकं. तव नीचोष्ठः अधरः यथा रक्तः अस्ति तथा रक्तवर्णात्मकं बिम्बफलं दशति. बिम्बफलम् एषः दशति. न खादन्नस्ति, भुञ्जानः नास्ति, केवलं चञ्च्वा एवं दशति.
शुकशावकः पश्यतु तव ओष्ठसमानं बिम्बफलं दशति। एतद् बिम्बफल दंशनार्थम् एषः कीदृशं तपः कृतवान्? कस्मिन् वा पर्वते? क्व शिखरिणि? शिखरिन् शब्दः शिखरिन् सप्तम्यां पर्वते कस्मिन् पर्वते किन्नाम कियच्चिरं कियत् दीर्घकालिकं किमभिधानं किं नामकं तपः असौ अकरोत् येन तवाधरपाटलं बिम्बफलम् अयं दशति। तव नीचोष्ठवत् पाटलं रक्तवर्णात्मकं बिम्बफलं दशति। तव नीचोष्ठसादृश्ययुक्तं बिम्बफलं द्रष्टुमेव तावत् तपः कृतवान् इत्यर्थः। प्रायः पूर्वजन्मनि अयं शुकशावकः कुत्रचित् पर्वते स्थित्वा बहु दीर्घकालपर्यन्तं किमपि विशिष्टनामोपेतं तपः कृतवान्। पञ्चाग्नितपः एवं तपांसि सन्ति नाना तपांसि किमपि विशिष्टं तपः कृतवान्। अन्यथा तव ओष्ठसमानं बिम्बफलं खादितुं न शक्नोति। महत्तपः कृतवान्। वक्ता कथय वक्ता नाम कविकल्पितपात्ररूपेण स्थितः वक्ता। सः कथयति सुमुखी हे सुन्दरी कस्मिन् क्वनु शिखरिणि कस्मिन् वा पर्वते कियच्चिरं कियद्दीर्घकालपर्यन्तम् असौ कियन्नामकं तपः किं नामकं तपः अकरोत् कृतवान् येन तपसा इत्यर्थः। तवाधरपाटलं बिम्बफलम् अयं दशति। तव अधरवत् रक्तवर्णात्मकम् इदं बिम्बफलम् एषः दशति। तत्र व्यङ्ग्यार्थः कीदृशः अस्ति इति दर्शयति। अनेन कविनिबद्धस्य कस्यचित् कामिनः प्रौढोक्तिसिद्धेन वस्तुना तवाधरः पुण्यातिशयलभ्यः इति वस्तु प्रतीयते। कविनिबद्धस्य कस्यचित् कामिनः इयं प्रौढोक्ति वस्तुस्थितिः एवं न। शुकः बिम्बफलं द्रष्टुं बहुपुण्यं कुर्यादिति तु नास्ति। तथा नास्ति। कविप्रौढोक्तिसिद्धः अयमर्थः। कवि निबद्ध वक्तृप्रौढोक्तिसिद्धः। कवेः साक्षात् वाक्यं न भवति, पात्ररूपस्य वाक्यं। तदेव कथयति कविनिबद्धस्य कस्यचित् कामिनः प्रौढोक्तिसिद्धेन वस्तुना। प्रौढोक्तिसिद्धं वस्तु अस्ति वाच्यस्तरे अस्ति। तेन वस्तुना वाच्यार्थेन कीदृशः अर्थः विद्यते? तवाधरः पुण्यातिशयलभ्यः। प्रियतमः प्रियतमां कथयति यत् तव अधरः पुण्यातिशयलभ्यः। पुण्याधिक्यम् अस्ति चेदेव लभ्यते, सामान्यानां तु न लभ्यते। यतोहि तव ओष्ठसमानं बिम्बफलं द्रष्टुमेव कुत्रचित् पर्वते बहु दीर्घकालपर्यन्तं तपः कृतवान् अयं शावकः, शुकशावकः। तव ओष्ठस्य वर्णः तत्र अस्ति तावदेव। तावदपि प्राप्तुं तावत् तपः कृतं। तपसा पुण्यं लब्ध्वा तादृशं फलमिदानीं सः दशति। तर्हि तव ओष्ठमेव द्रष्टुं
कियत् पुण्यं, पुण्यातिशयः आवश्यकः, अत्यन्तपुण्यम् आवश्यकम्। केवलम् एवम् एकं द्वयं दानम् इत्यादिकं न भवति। तवादरः पुण्यातिशयलभ्यः इति व्यङ्ग्यार्थः। सत्यम् इति प्रतीयते, इति वस्तु प्रतीयते, वस्तुना वस्तु वाच्यस्तरेपि केवलं वस्तु, कोऽपि अलङ्कारः नास्ति, व्यङ्ग्यस्तरेपि कोऽपि अलङ्कारः नास्ति। अलङ्काररूपी अर्थः वाच्ये व्यङ्ग्ये न दृश्यते। तस्मात् वस्तुना वस्तुध्वनिः, वस्तु अपि कीदृशं प्रौढोक्तिः, वास्तविकं न। प्रौढोक्तिः कीदृशी, कवि निबद्ध प्रौढोक्तिः, कवेः अपि साक्षात् नास्ति। अत्र अनेन कविनिबद्धस्य कस्यचित् कामिनः प्रौढोक्तिसिद्धेन वस्तुना तवादरः पुण्यातिशयलभ्यः इति वस्तु प्रतीयते। सुभगे कोटिसंख्यत्वम् उपेत्य मदनाशुगैः वसन्ते पञ्चता त्यक्ता पञ्चतासि वियोगिना। सुभगे कोटिसंख्यत्वम् उपेत्य मदनाशुगैः वसन्ते पञ्चता त्यक्ता पञ्चतासि वियोगिना। तत्र सुभगे इति सम्बोधनं स्यात्। भवतां ग्रन्थे किमस्ति? सम्बोधनं। सुभगे इति सम्बोधनं कृतवान् कश्चित्। सुभगे हे सुन्दरी सौभाग्यवती एवमपि अर्थः। मन्मथस्य कति बाणाः? पञ्चबाणाः सन्ति। अरविन्दम् अशोकञ्च चूतञ्च नवमल्लिका नीलोत्पलञ्च पञ्चैते पञ्चबाणस्य सायकः। पञ्चबाणाः अर्थात् मन्मथस्य पञ्चानां बाण पञ्चत्वमस्ति। पञ्चबाणः इत्येव प्रसिद्धः। वसन्ते वसन्तकाले मदनाशुगैः मन्मथस्य बाणैः, आशुगः नाम बाणः, आशुगैः मन्मथस्य बाणैः कोटिसंख्यत्वम् उपेत्य, कोटिसंख्यत्वं प्राप्य अर्थात् कोटि प्रकारेण कोटि वेदेन स्थित्वा कोटि रूपाणि प्राप्य केवलं पञ्चबाणाः पूर्वम् अस्मिन् काले तस्य कोटिशः बाणाः, कोटिसंख्यत्वं प्राप्ताः अस्य बाणाः। अन्येषु कालेषु केवलं पञ्चबाणाः। ते पञ्चबाणाः पञ्चभिः बाणैः कोटिसंख्यत्वं प्राप्तः। यथा कृष्णः एव कौरवस्य आस्थाने सहस्राधिककृष्णरूपेण स्थितः। दुर्योधनः कृष्णं बन्धितुमुद्युक्तः, तदा कृष्णः सहस्ररूपेण स्थितः। तत्रापि कृष्ण, अत्रापि कृष्ण, कृष्ण कृष्ण कोटिसंख्यत्वं प्राप्तः। कं बध्नाति दुर्योधनः? एनं कृष्णं स्वीकरोति तत्रापि सन्ति कृष्णाः। कं कृष्णं बध्नाति? एक एव कृष्णः सहस्रसंख्यत्वं प्राप्तवान्। एवं मन्मथस्य पञ्चबाणाः कोटिसंख्यत्वं प्राप्ताः। कदा? वसन्ते। तथा प्राप्य उपेत्य प्राप्य तैः पञ्चता त्यक्ता, पञ्चत्वं त्यक्तं। कोटिसंख्यत्वं प्राप्तं, पञ्चत्वं त्यक्तं। केवलं पञ्चसंख्या परिमिताः बाणाः इति नास्ति। इदानीं कोटिसंख्याकाः सन्ति। तदा किं जातं?
वियोगिनां पंचता आसीत् वियोगिनां विरहिणां पंचता मृत्युः आसीत्। पंचत्वं पंचता मृत्युः पंचत्वम् इति शब्दस्य मृत्युः इत्यर्थः। वियोगिनां पंचता आसीत्। वियोगिनः कदाचित् दूरे वर्तमानाः पत्नीतः दूरे स्थिताः बहुकालपर्यन्तं वियोगिनः इति उच्यन्ते। वसन्तकालः आगच्छति चेत् विरहपीडा तेषां वर्धते इति उच्यते। विरहपीडा कुतः वर्धते? मन्मथः तानेव जनान् लक्ष्यीकृत्य कोटिसंख्याकान् बाणान् प्रयुङ्क्ते बाणप्रयोगं कुर्वन् तिष्ठति। वसन्तकाले मन्मथस्य बाणाघातं प्राप्तवान् जनः कामपीडितो भवति। कामपीडायाः अन्तिमावस्था अस्ति मरणम्। 10 अवस्थाः सन्ति, इदानीं स्मरणे नास्ति। 10 अवस्थाः सन्ति कामस्य। कामपीडिताः युवत्यः युवकाः प्रथमं केवलं दर्शनं स्मरणम् इत्यादिकं भवति। प्रियतमस्य स्मरणं करोति युवती। परं किमपि अस्ति 10 अवस्था। ततः परम् अन्यैः साकं सम्भाषणं त्यजति। आहारं न्यूनं स्वीकरोति। एकैकं त्यजति। ततः परं प्रतिदिनं सायंकाले ज्वरः आरभ्यते, कामज्वरः। मेडिसिन् स्वीकरोति। तत् किमुच्यते, कार्यं न करोति। तेन रियाक्षन् भवति। वस्तुतः देहे दोषः अस्ति चेत् कार्यं करोति, रियाक्षन् भवति। अन्यैः साकं न सम्भाषते। गच्छामः भवन्तः, अहं न गच्छामि। क्रीडामः, किञ्चित् क्रीडामः, मम मास्तु, अहं न क्रीडामि। सर्वत्र विरतिः विरसः। एवं गच्छति अन्ते मरणम्। कामेनैव मरणम्। कामभावातिशयः भवति मनसः अत्यन्तिकस्थितिः भवति, हार्ट् अटैक्। हार्ट् बीटिंग् स्थगितं भवति। गतः मन्मथबाणप्रयोगस्य एतत् आर्यन्तिकं फलम्। वियोगिनां तथा भवति। तथैव दूरे पतिः कथय किं करणीयमद्य इति कश्चित् श्लोकः अस्माभिः पूर्वं दृष्टः। कालो मधुः कुपित एष च पुष्पदन्वा। मन्मथस्य आशुगैः मदनाशुगैः मन्मथस्य बाणैः कोटिसंख्यत्वं प्राप्य कोटिसंख्यत्वम् उपेत्य नाम प्राप्य पंचता त्यक्ता, पंचत्वं त्यक्तं, पंचत्वसंख्या त्यक्ता अस्ति। तदा एव वियोगिनां विरहिणां पंचता मृत्युः आसीत्। पंचभिः बाणैः सह बाणप्रयोगं करोति चेदेव लोकः तत् सोढुं न पारयति, न शक्नोति।
कोटिशः बाणैः बाणप्रयोगं करोति चेत् कोऽपि सोढुं न शक्नोति। तदेव कदाचित् भृगुमहर्षिः कञ्चित् यागं कृतः। यागस्य अन्ते अर्पणं कर्तव्यम्। इन्द्राय अर्पणं कुर्मः चेत् इन्द्रः अत्यन्तं क्षुद्रः जनः इति भाति। यदि मम यागं स्वीकर्तुम् अर्हन्ति तर्हि त्रिषु मूर्तिषु अन्यतमः कश्चिदर्हति। ब्रह्मसमीपं गतः। ब्रह्मा शारदया साकमस्ति, सरस्वत्या साकमस्ति। सरस्वती किमपि वीणां वादयति, बहु सम्यक् अस्ति बहु सम्यक् अस्ति इति कथयन् अस्ति ब्रह्मा। दृष्टवान् मम ईदृशं श्रेष्ठं यागं प्राप्तुम् एषा नागता। अयं स्त्री रसिकः, एषः कामाक्रान्तः। तं शप्त्वा भवतः भूलोके पूजा एव मास्तु, पूजायोग्यः नास्ति भवान्। तस्मात् ब्रह्मणः लोके पूजा नास्ति। पूजा अस्ति वा? ब्रह्मपूजा, ब्रह्मणः मन्दिरम्। भृगुमहर्षेः शापः। ततः परं विष्णुसमीपं गतवान्, शिवसमीपं गतवान्। सः पार्वतीम् आलिङ्ग्य एव अस्ति। शीतप्रदेशः अस्ति, कैलासः, पार्वतीम् आलिङ्ग्य एव अस्ति। तदपि दृश्यम् एषः सोढुं न शक्तः। महादेवः इत्युच्यते एवं कामपीडितः अस्ति, क्षणं वा भार्यां त्यक्त्वा स्थातुं न पारते। भवतः मूर्तिपूजा लोके मास्तु इति शापं दत्तवान्। मूर्तिपूजा नास्ति। शिवस्य मूर्तिपूजा अस्ति वा? लिङ्गं। शिवः इति आकृतिरेव नास्ति। लिङ्गशब्दस्य अर्थः एव चिह्नं। पुनः वैकुण्ठं गतवान्। अन्तिमम् एकं पश्यामः, तत्रापि डौट् अस्ति। गतवान्, विष्णुः शयानः अस्ति, तस्याः पादं स्वीकृत्य मर्दनं कुर्वाणः अस्ति, मृद्नन्ती अस्ति लक्ष्मी। विष्णुः शयानः अस्ति, अत्यन्तम् आलस्यस्य लक्षणं। जगत्पालकः एवं रेस्ट् स्वीकरोति, जगति किं स्यात्? पुनः लक्ष्मी पार्श्वे, तां त्यक्त्वा स्थातुं न शक्नोति एषः। तस्मात् गत्वा शिरः न वक्षसि एव पादाघातं कृतः। महान् क्रोधः उत्पन्नः, शापं न प्रदत्तवान्, गतवान्। विष्णोः वक्षसि एव। एवं सर्वे कामपीडिताः। पञ्चबाणाः सन्ति चेदेव जगत् चालयति। कोटिसङ्ख्याकाः बाणाः उत्पन्नाः चेत् मरणमेव वियोगिनः। किम्? ततः परं सः विष्णवे अर्पयति। कथामपि सम्यक् न स्मरामि, विष्णवे अर्पयति।
तस्मादिदानीं शिवस्य मूर्तिपूजा नास्ति, ब्रह्मणः पूजा एव अस्ति। भृगुशापस्य कारणम्। विष्णुः किमपि न कृतवान्, सः तथैव अस्ति। सः उच्यते कैसे? मदनाशुगैः मन्मथस्य बाणैः तथा कृतं वियोगिनां पञ्चता इति श्लोकः। अत्र कीदृशः ध्वनिः दर्शयति। अत्र कविनिबद्धवक्तृप्रवरोक्तिसिद्धेन कामशराणां कोटिसङ्ख्यत्वप्राप्त्य निखिलवियोगिमरणेन वस्तुना शराणां पञ्चता शरान् विमुच्य वियोगिनः श्रिता इव इति उत्प्रेक्षालङ्कारो विद्यते। सत्यम्। अत्र सुभगैः सम्बोधनं कृतवान् कश्चित् जनः कविना पात्ररूपेण कल्पितः, कविनिबद्धः। तत्र मन्मथस्य बाणाः कोटिसङ्ख्यत्वं प्राप्ताः इत्यादिकं केवलं कल्पितं, वास्तविकं नास्ति। कविनिबद्धप्रौढोक्ति। तत्र किं वर्णितमस्ति? कामशराणां कोटिसङ्ख्यत्वप्राप्त्य, कामस्य शराणां बाणानां कोटिसङ्ख्यत्वप्राप्तिः जाता। ततः परं निखिलवियोगिनां मरणं जातम् इति वस्तु। सर्वेषां वियोगिनां मरणमेव जातम् इति वस्तु। तेन वस्तुना व्यङ्ग्यः इत्थं भवति। शराणां पञ्चता शरान् विमुच्य वियोगिनः श्रिता इव। शराणां पञ्चता या आसीत् सा पञ्चता शरान् त्यक्त्वा वियोगिजनान् आश्रिता इव इति उत्प्रेक्षालङ्कारं विद्यते। सत्यं सम्यक् परिशील्यमाने तथा भवति। एकशब्दप्रतिपाद्यत्वं सादृश्यम् इत्यपि साहित्यशास्त्रे स्वीक्रियते। एकशब्दप्रतिपादितत्वम् अपि सादृश्ये हेतुः। पञ्चता पञ्चता इति शब्दः अस्ति। द्वयोः शब्दयोः वस्तुतः भिन्नः भिन्न एव अर्थः अस्ति। एकत्र पञ्चता नाम पञ्चसङ्ख्या उच्यते, अपरत्र पञ्चता नाम मृत्युः उच्यते। बाणेषु पञ्चत्वं नाम पञ्चसङ्ख्या, वियोगिजनेषु पञ्चत्वं नाम मृत्युः। बाणेषु स्थिता पञ्चता वियोगिनः जनान् आश्रिता इत्यत्र पञ्चता साम्यं स्यात् खलु, अन्यथा तथा वक्तुं न शक्यते। सादृश्ये किं कारणम्? एकशब्दप्रतिपाद्यते, एकेन शब्देन प्रतिपाद्यते, अर्थः भिन्नः अस्तु। एकशब्दप्रतिपादितत्वम् अस्य अस्य च अस्ति इति कारणात् एतयोर्मध्ये अभेदः। एतत् विद्वन्मानसहंसा
इत्यादि उदाहरणम् अत्र विद्वन्मानसहंसा इत्यस्ति। विद्वन्मानस राजहंस इत्यादि श्लोक। कस्यचित् राज्ञः आस्थाने कश्चित् कविः तम् इत्थं वर्णितवान्, त्वं विद्वन्मानस राजहंस। शार्दूलविक्रीडितछन्दसः श्लोकः अग्रे गच्छति। अत्र विद्वत् शब्देन पंडिताः उच्यन्ते। तेषां मानसं नाम मनः, चित्तं तु चेतो हृदयं, स्वान्तं मानसं मनः। मानसं नाम मनः। विदुषां मानसे त्वं राजहंसः। राजहंसः मनसि अस्ति वा, तिष्ठति वा कुत्रचित् लोके? मनसि न तिष्ठति राजहंसः, सरोवरे तिष्ठति। विद्वन्मानस राजहंसः इति प्रयुक्तवान् कवि। तर्हि इत्थं प्रयोक्तुः तस्य मनसि कः भावः अस्ति? मानसशब्दस्य द्वौ अर्थौ। मनः मानस सरोवरः। द्वौ अर्थौ, द्वयोः अर्थयोः अभेदः। एतयोः मध्ये सादृश्यं किमपि नास्ति। एकशब्दप्रतिपाद्यत्वमेव सादृश्यहेतुः। एवं न स्वीक्रियते चेत् इदानीं पश्यन्तु, पण्डितानां मानसं चित्तम् एव मानस सरोवरम् इति स्वीकृतं चेदेव राजहंस इति संगच्छति। मानसं मानसमेव। एवं मानसरूपे मानस तटाके राजहंसः तिष्ठति। पंडितानां मनः मानस सरसि, तत्र त्वं राजहंसः। केवलं मानस सरोवरार्थः स्वीक्रियते चेत् विद्वन्मानस इति न युज्यते, उल्टा भवति। तर्हि पंडितानां मनः एव मानस सरोवरः इति अर्थः स्वीक्रियते चेदेव विद्वन्मानसः। मानसं मानसमेव इति कुतः स्वीक्रियते? पुनः तथा ध्वनि उत्पादकं तत् एतत् स्थापयति, सैलेन्सर् तादृशमेव स्थापयति। वस्तुतः अस्य बेन् अस्ति। पोलिस् जनैः तस्य ग्रहणं न क्रियते। ध्वनिः एवं न भवेत्। ध्वनिवर्धकयन्त्रमेव सैलेन्सर् नाम ध्वनिं शामयति, सैलेण्ट् करोति, ध्वनिं वर्धयति। बेंगळूरु मध्ये, बाम्बे मध्ये केषुचित् स्थलेषु नियमः अस्ति सम्प्रति। केषुचित् स्थलेषु हॉर्न् न कर्तव्यं। हॉर्न्
बैक्यानस्य कस्यचिदपि हार्न् न भवेत्, शब्दमालिन्यं भवति। तत्र क्रियते चेत् झटिति गृहीतो भवति। तत्र वृथा एव हार्न् करोति, वृथा शीघ्रं चालयति, अत एव हार्न् करोति। तस्मात् पञ्चता नाम तथा एक शब्द प्रतिपाद्यत्वात् पञ्चसङ्ख्यायाः मृत्योश्च ऐक्यम्। तत् ऐक्ये प्राप्ते सति पञ्चतां त्यक्तवन्तः आशुगाः बाणाः पञ्चतां क्षिप्तवन्तः, मास्तु भवान् गच्छतु। इदानीं सा पञ्चता कुत्र गता? वियोगिजनान् गता। गता नाम साक्षात् न गता इव। जडपदार्थत्वात् तत्र चेतनवत् वास्तविकत्वं न स्वीक्रियते। गमने गता इव इति उत्प्रेक्षा भवति। पञ्चता शरान् विमुच्य वियोगिनः श्रिता इव इति उत्प्रेक्षालङ्कारो व्यज्यते। तर्हि कविनिबद्धवक्तृप्रौढोक्तिसिद्धेन वस्तुना वाच्यरूपेण वस्तुना उत्प्रेक्षालङ्कारः व्यज्यते। कविनिबद्धवक्तृप्रौढोक्तिसिद्धेन वस्तुना अलङ्कारध्वनिः, कविनिबद्धवक्तृप्रौढोक्तिसिद्धेन वस्तुना अलङ्कारध्वनिः। मल्लिका मुकुले चण्डि भाति गुञ्जन् मधुरतः प्रयाणे पञ्चबाणस्य शङ्खमापूरयन्निव। कस्यचित् प्रियतमस्य भार्या कुपिता अस्ति, नायकस्य भार्या प्रियतमा कुपिता अस्ति, तामिदानीं सान्त्वये, चाटूक्त्या सान्त्वये, चाटूक्त्या किञ्चित् हासं जनयति। चण्डी हे कोपने कोपिष्ठे मल्लिका मुकुले, मल्लिका कोरके, मुकुलं नाम कोरकं, पुष्पं पुष्पस्य प्रागवस्था मुकुलम् इति उच्यते। मुकुलं कोरकं, मल्लिका मुकुले तत्र मधुव्रतः मधुकरः भाति शोभते दृश्यते। कीदृशः सन् भाति? पञ्चबाणस्य प्रयाणे शङ्खम् आपूरयन्निव भाति। पञ्चबाणस्य अर्थात् मन्मथस्य प्रयाणे, मन्मथस्य यात्राकाले, दिग्विजय यात्राकाले शङ्खम् आपूरयन्निव, शङ्खम् आध्माति इव, शङ्खं वादयति इव, नादयति इव भाति। अर्थात् तत्र पुरस्तात् मल्लिका लता अस्ति, तस्यां मुकुलमस्ति, मुकुले भ्रमरः अस्ति। मुकुलम् एवमस्ति चेत् भ्रमरः आगतवान् अत्र, सः गुञ्जन् अस्ति। गुञ्जन् अस्ति नाम ध्वनिं कुर्वाणः नास्ति।
तत् शङ्खनादं कुर्वाण इव अस्ति इति दृश्यते। शङ्खः अपि वैट् भवति, शङ्खम् आपूरयन्ति। आपूरयति नाम शङ्खं वायुना पूरयति, वायुना पूरयति नाम नादयति इत्यर्थः। शङ्खं नादयति। पञ्चबाणस्य मन्मथस्य प्रयाणे दिग्विजययात्रायां शङ्खध्वनिं करोति इव भाति। अर्थात अस्मिन् काले मन्मथस्य यात्रा प्रवर्तते। मन्मथः सर्वत्र गत्वा बाणप्रयोगं करोति। सुरभिकालः अयम्। सुरभिकाले मन्मथः बाणप्रयोगं करोति। तस्य दिग्विजय यात्रा चलति। यात्रायां नाना ध्वनयः वर्तन्ते। दिग्विजयं करोति नाम युद्धमेव करोति इत्यर्थः। युद्धारम्भे किं सम्भवति? शङ्खनादः भवति। भगवद्गीताग्रन्थस्य प्रारम्भे एव शङ्खनादः। युद्धात् पूर्वं शङ्खनादः। प्रयाणे शङ्खनादं कुर्वाणः इव दृश्यते। सम्यक् वर्णितं, सम्यक् उत्प्रेक्षा। हे चण्डी, हे कोपने, मल्लिकामुकुले, मल्लिकापुष्पस्य कोरके गुञ्जन् मधुव्रतः ध्वनिं कुर्वाणः भ्रमरः पञ्चबाणस्य प्रयाणे मन्मथस्य यात्रायां शङ्खम् आपूरयन्निव शङ्खाध्वानं कुर्वाणः इव, अर्थात् शङ्खं नादयन् इव भाति। अत्र कविनिबद्धवक्तृप्रौढोक्तिसिद्धेन उत्प्रेक्षालङ्कारेण कामस्य अयम् उन्मादकालः, उन्मादकः कालः प्राप्तः। तत् कथं मानिनि मानं न मुञ्चसि इति वस्तु विद्यते। सत्यम्। अत्र वाच्यस्तरे उत्प्रेक्षालङ्कारः अस्ति। संभावना स्यात् उत्प्रेक्षा। संभावना नाम ऊहः। एवं स्यात्, एषः स इव स्यात् इत्यादि ऊहः क्रियते चेत् उत्प्रेक्षा भवति। उत्प्रेक्षा सुन्दरतया अस्ति चेत् अलङ्कारः भवति। पूर्वस्मिन् वर्षे भवद्भिः अयम् अलङ्कारः दृष्टः आसीत्, उत्प्रेक्षालङ्कारः। इव इति भवति। सः तत्र गच्छति इव, स्थितः एव गच्छति इव। उत्प्रेक्ष संभावना। सूर्यः समुद्रे पतति इव। सूर्यास्तकाले सूर्यः समुद्रे पतति इव। इव शब्दप्रयोगात् तत्र सादृश्यं न उच्यते। सादृश्ये वर्णनीये द्वयमावश्यकम्। मुखं चन्द्र इव अस्ति, सूर्यः पतन् इव दृश्यते इत्यत्र किमस्ति? अन्यत् सूर्यम् अन्यत् नास्ति। उत्प्रेक्ष। मन्ये शङ्के ध्रुवं प्रायः, मन्ये शङ्के ध्रुवं प्रायः नूनमित्येवमादयः उत्प्रेक्षा वाचकाः प्रोक्ताः। इव शब्दोऽपि तादृशः। इव शब्दोऽपि तादृशः। इव इति शब्दः अपि प्रसङ्गानुसारेण उत्प्रेक्षावाचकः अस्ति। अत्र तथा भवति। पञ्चबाणस्य प्रयाणे शङ्खम् आपूरयन् इव।
पंचबाणस्य प्रयाणे शंखं नादयति इव दृश्यते। पुष्पबाणस्य प्रयाणे अर्जुनः इव शंखम् आपूरयति इव एवं न उक्तं खलु। अर्थात उपमानम् अत्र न स्वीकृतम्, चंद्रादि पदार्थ न स्वीकृतम्, अथापि इव शब्दः प्रयुक्तः अस्ति। तेनैव ज्ञायते अत्र सादृश्यं न वर्णितम्, उत्प्रेक्षा अस्ति। तस्मात् वाच्यस्तरे उत्प्रेक्षा अस्ति। कविनिबद्धवक्तृप्रौढोक्तिसिद्धेन उत्प्रेक्षालङ्कारेण कामस्य अयम् उन्मादकः कालः। तादृशवाच्यार्थेन उत्प्रेक्षालङ्काररूपवाच्यार्थेन एवं व्यज्यते कामस्य अयम् उन्मादकः कालः प्राप्तः अस्ति। तस्मात् कथं मानिनी, हे मानिनी स्वाभिमानवती, मानं न मुञ्चसि, कथं न मुञ्चसि? मानः नाम स्वाभिमानेन क्रोधः क्रियते खलु, वाक्यं न श्रूयते, किमपि कार्यं न करोति, न करोमि अहं किमिति कापि प्रतिज्ञा क्रियते। मान क्रोधेन किमपि क्रियते, भाषणमेव न क्रियते, न पश्यति, न शृणोति, तस्य मानम् इति नाम। मानः दुस्त्यजः खलु सुखादपि मानः इति उक्तवान् मागधवी। सुखं दुःखं वा त्यक्तुं वयं शक्नुमः, मानं त्यक्तुं न शक्नुमः। दुस्त्यजः खलु सुखादपि मानः। ये मानिनी मानं न मुञ्चसि। कामस्य उन्मादकः कालः प्राप्तः अस्ति। सम्प्रति क्रोधं स्वाभिमानं मानं सर्वमेकं त्यक्त्वा मया साकं क्रीडां करोतु इत्यर्थः। किमर्थं न मुञ्चसि? मन्मथस्य प्रयाणे शंखम् आपूरयन्निव दृश्यते। मन्मथस्य प्रयाणमिदानीं चलदस्ति चेत् इदानीं कामोत्सवकाले युक्तं क्रोधः क्रियते चेत् एतत् न शोभते। तस्मात् कथं मानं न मुञ्चसि इति वस्तु व्यज्यते। कविनिबद्धवक्तृप्रौढोक्तिसिद्धेन उत्प्रेक्षालङ्काररूपेण वाच्यार्थेन किञ्चित् वस्तु व्यज्यते। कामोत्सवः सम्प्रति वस्तुतः चलति, किन्तु त्वं मानं न मुञ्चसि। मानं न मुञ्चति चेत् अत्र एन्जाय् कर्तुं न शक्यम्। मानत्यागः आवश्यकः, निरभिमानता आवश्यकी। विरामात् श्वः